ॐ योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यम्। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ शान्तिः शान्तिः शान्तिः। परमश्रद्धेयाः परमपूज्याः अनवरतस्मरणीयाः एतस्य प्रवासतीर्थस्य अधिष्ठातारः प्रथमज्योतिर्लिङ्गाः भगवन्तः श्रीसोमनाथचरणाः, श्रावणमासस्य अधिष्ठातारः भगवन्तः पुराणपुरुषोत्तमाः, भगवन्तः रसराजप्रभवः, अस्माकं सद्गुरवः पूज्याः गुरवः, तथा च शास्त्रप्रणयिनः विद्याव्यासङ्गिनः श्रवणभक्तिनिष्ठाः संस्कृतभाषानुरागिणः सद्ग्रन्थं सेवमानाः भवन्तः सर्वेऽपि सज्जनाः स्वजनाश्च। भगवतः पुराणपुरुषोत्तमस्य कृपाप्रसादेन विभोर्वात्सल्येन अद्य पुनरेकवारम् अस्माभिः परमपावनेऽस्मिन् श्रावणमासे शुक्लपक्षे पञ्चम्यां भौमवासरे एतदनुसारं जुलै मासस्य 29तमे दिनाङ्के 25-उत्तर-द्विसहस्रतमे वर्षे विद्याव्यासङ्गं कर्तुं शास्त्रचर्चां कर्तुं भगवत्पादानां वाणीं गातुं श्रोतुं च अस्माभिः अवसरः सम्प्राप्तः। इदमस्ति अस्माकं सर्वेषां परमं सौभाग्यम्। अत्रावसरे भवत्सुविराजमानं परमात्मानं नत्वा भवतां समेषां स्वागतं च कृत्वा पुनरेकवारं काचिदस्माभिः मिलित्वा सद्ग्रन्थस्य यात्रा विधीयते। मङ्गले मङ्गलं कुर्यात् इति धिया मङ्गलाचरणपूर्वकं स्वजीवनं मङ्गलं कुर्मः। सर्ववेदान्तसिद्धान्तगोचरं तमगोचरं गोविन्दं परमानन्दं सद्गुरुं प्रणतोऽस्म्यहम्। भगवत्पादाः घटाकाशे अस्माकं स्थितिः दीर्घकालीना मास्तु महाकाशे अस्माकं स्थितिः भवतु। तद्वत् जीवात्मभावेन अस्माकं स्थितिः मास्तु परमात्मनि अस्माकं विलीनीकरणं भवतु इति धिया उत्तमसम्बोधनपूर्वकं प्रेरितवन्तः। ततः अग्रे काचिदस्माभिः यात्रा क्रियते। स्वप्रकाशमधिष्ठानं स्वयंभूय सदात्मना ब्रह्माण्डमपि पिण्डाण्डं त्यज्यतां मलभाण्डवत्। एतस्मिन् श्लोके भगवत्पादाः किं कथयन्ति तद्वयं क्रमेण पुनः पदच्छेदपदार्थोक्ति विग्रहो वाक्ययोजना आक्षेपश्च समाधानं व्याख्यानं षड्विधं स्मृतं। तर्हि अनया परंपरया
वयं किमपि ज्ञातुं यतामहे। स्वप्रकाशम् अधिष्ठानं स्वयं भूय सदा आत्मना ब्रह्मांडम अपि पिंडांडम त्यज्यतां मलभाण्डवत् इति पदच्छेदः। किं कथयति भगवत्पादः पुनः? तर्हि अत्र भगवत्पादाः कथयन्ति स्वप्रकाशं, स्वस्य प्रकाशं, प्रकाशः स्वस्य प्रकाशः स्वयं प्रकाशः, अर्थात परमात्मना अस्माकं शरीरे आत्मरूपस्य आत्मतत्त्वस्य स्थापनां कृत्वा एव वा स्थापना कृत्वा एव एकः प्रकाशः स्थापितः वर्तते। अस्माकं मुखे तेजः अस्ति वा अस्माकं शरीरं तेजोमयम् अस्ति, तस्य कारणं वर्तते अस्माकं शरीरे एकः आत्मा अस्ति, यस्य आत्मनः तुलना प्रायः सूर्येण सह भवति। यथा सूर्यस्य एकः प्रकाशः भवति तद्वद् अस्माकं शरीरे स्थितस्य आत्मतत्त्वस्यापि एकः विशिष्टः प्रकाशः भवति। तेन कारणेन कदाचित् अस्माकं शरीरं तेजोमयं प्रतीयते। अधिष्ठानम्, अधिष्ठान शब्दस्य बहवः अर्थाः भवन्ति। अधिष्ठानं तथा कर्ता करणं च पृथग्विधम्। तर्हि तत्र अधिष्ठानम् इत्यस्य एकः अर्थः भवति स्थानं, नगरं, प्रभावः। एवं प्रकारेण विविधाः अर्थाः सन्ति। अधिष्ठानं स्थानं, प्रकाशस्य एकं स्थानं। यत् पिण्डे तद् ब्रह्माण्डे, यदस्माभिः उच्यते तद्वद् यथा ब्रह्माण्डे कश्चिदेकः सूर्यः, वस्तुतः शास्त्रेषु तथा प्रोक्तं वर्तते यत् ब्रह्माण्डे 12 सूर्याः सन्ति। तर्हि अस्माकं शरीरे एकः सूर्यः वर्तते यस्य नाम अस्ति आत्मा। आत्मा जगतस्थस्थूखश्च, सूर्य आत्मा जगतस्थस्थूखश्च। रुद्राष्टाध्याय्यां 4थे अध्याये आगच्छति। किन्तु ब्रह्माण्डे यः सूर्यः वर्तते सः सूर्यः यात्रां करोति, प्रतिदिनं पूर्वस्यां दिशि उदेति, पश्चिमदिशि अस्तं गच्छति। तद्वत् अत्र अस्माकं शरीरे एकः सूर्यः अस्ति यस्य संज्ञा यस्य नाम वर्तते आत्मा, किन्तु तस्य प्रतिदिनं यात्रा न भवति, एकस्मिन् स्थाने भवति, हृदयाकाशे भवति। अंगुष्ठमात्रपुरुषः। एवं च यथा सूर्यस्य एकः विशिष्टः प्रकाशः भवति तद्वद् अस्माकं शरीरे यः आत्मा अस्ति तस्य आत्मनः एकः विशिष्टः प्रकाशः वर्तते। तेन कारणेन अस्माकं नेत्रयोः अपि ज्योतिः अस्ति, ललाटे भालप्रदेशे अपि कदाचित् तेजः प्रतीयते। एवं च शरीरे यत्र कुत्रापि अस्माभिः त्वक् अवलोकनं क्रियते, किन्तु तत्रापि यत् तेजः अस्ति तत् तेजः विद्धि मामकमिति परमात्मना यथा गीतायाम् उक्तं, तर्हि सूर्ये अपि तेजः परमात्मनः वर्तते, चंद्रमसि अपि तेजः परमात्मनः एव वर्तते, अग्नौ अपि तेजः परमात्मनः वर्तते। तद्वद् अस्मासु अपि एकं विशिष्टं तेजः अपि आत्मनः वर्तते। स एव आत्मा परमात्मनि विलीनः भवति, स्थितः भवति, स्थिरः भवति। अत्र भगवत्पादाः कथयन्ति स्वयं भूय, अर्थात तस्य यथा सूर्यस्य प्रकाशः वर्तते तादृशः त्वमपि स्वयं प्रकाशः, स्वयं भूय। अस्माभिरेव
ब्रह्म अपि एकं प्रकाशतत्त्वमस्ति इति कृत्वा वयं वदामः। बृहदारण्यकोपनिषदि उक्तं वर्तते, असतो मा सद्गमय, तमसो मा ज्योतिर्गमय, मृत्योर्मा अमृतं गमय। तर्हि अत्र तमसो मा ज्योतिर्गमय इत्यस्य अर्थः अंधकारात् प्रकाशं प्रति अस्माकं यात्रा भवेत्, अज्ञानात् ज्ञानं प्रति अस्माकं यात्रा भवेत्। तर्हि अत्रापि परमात्मना भगवत्पादेनापि तथैव उच्यते, कथ्यते यत्त्वयि प्रकाशः वर्तते, परब्रह्म तत्त्वं यदस्ति तत्तत्त्वमपि प्रकाशमयं वर्तते। अतः प्रकाशात् प्रकाशं प्रति गन्तव्यम्, अंधकारात् प्रकाशं प्रति गन्तव्यम् इति न। मया त्वयि अपि प्रकाशः स्थापितः वर्तते, किन्तु तस्मात् प्रकाशात् ततोप्यधिकः प्रकाशः यत्र वर्तते तत्र अस्माभिः गन्तव्यमस्ति। सा अस्माकं यात्रा, सा यात्रा कर्तव्या वर्तते। तर्हि यात्रा तु बहूनां भवति, किन्तु यात्रार्थं चलित्वा एकस्मात् स्थानात् द्वितीयं स्थानं गन्तव्यं भवति इति न। एकस्मिन् स्थाने स्थित्वापि यात्रां कर्तुं शक्यते। शारीरिकी यात्रा भिन्ना वर्तते, आत्मनः यात्रा भिन्ना वर्तते, मनसः यात्रा तु सदा सर्वदा चलति एव। वस्तुतः मनसः यात्रा न भवति, मनसः प्रवासः भवति। यात्रा तु आत्मनः भवति। शरीरेण कदाचित् वयं तीर्थस्थानं गच्छामः, तीर्थयात्रां कुर्मः। या यात्रा शङ्करस्य त्रिभुवन विजये खाण्डवे चार्जुनस्य, या यात्रा राघवस्य जलनिधितरणे सेतुबन्धे समुद्रे, या यात्रा वायुसूनो रवसितगमने लक्ष्मणे शक्तिभिन्ने, सा यात्रा सिद्धिदात्री वसतु तव गृहे सर्वश व्यक्तदात्री। तर्हि यात्रा अस्माकं कुतः प्रारब्धा भवति, कुत्र च परिपूर्णा भवति, तद् महत्वपूर्णं वर्तते। अत्र भगवत्पादाः कथयन्ति प्रकाशात् प्रकाशं गन्तव्यं, किन्तु स्वल्प प्रकाशात् अधिक प्रकाशं गन्तव्यम्। अस्मासु अपि एकः प्रकाशः परमात्मना आत्मतत्त्वरूपेण स्थापितः वर्तते, किन्तु ततः आरभ्य ब्रह्मतत्त्वस्य यः प्रकाशः वर्तते तत्र अस्माभिः यात्रा कर्तव्या अस्ति। तद् एकं लक्ष्यम् अत्र परमात्मना स्थापितं वर्तते। अतः तद् अस्माभिः लक्ष्यं साधनीयमस्ति इति कृत्वा अत्र प्रोक्तं स्वप्रकाशम् अधिष्ठानं स्वयंभूय सदात्मना तव आत्मना। सदात्मना, सदा सर्वदा आत्मना स्वेनैव त्वया सः प्रकाशः प्राप्तव्यः वर्तते। त्वयि अपि प्रकाशः अस्ति, किन्तु सः प्रकाशः परिपूर्णः नास्ति। त्वया यात्रा तु कर्तव्या वर्तते। यथा मनुष्यः भूतलं प्रविशति, पश्चादुक्तं वर्तते चराति चरतो भगः। यः चरति तस्य भाग्यं चरति, यः चलति तस्य भाग्यं चलति, यः तिष्ठति तस्य भाग्यं तिष्ठति, यः उपविशति तस्य भाग्यम् उपविशति, किन्तु यः स्वपीति तस्य भाग्यमपि स्वपीति। तर्हि त्वया तु सदात्मना स्वयंभूय स्वप्रकाशम् अधिष्ठानं त्वया प्राप्तव्यमस्ति। ब्रह्माण्डम् अपि एवं च पिण्डाण्डम् अपि, अत्र अपि इति अव्ययपदम् उभयत्र स्थापनीयं वर्तते। ब्रह्माण्डमपि पिण्डाण्डमपि, अर्थात् पिण्डात् ब्रह्माण्डं प्रति गन्तव्यमिति न, पिण्डस्यापि त्यागः ब्रह्माण्डस्यापि त्यागः। एतस्मिन् श्लोके क्रियापदं किं प्रयुक्तं वर्तते भगवत्पादैः? त्यज्यताम्, त्यज्यताम् इति क्रियापदम्। किं त्यज्यतां? पिण्डाण्डं त्यज्यतां, ब्रह्माण्डम् अपि त्यज्यताम्। एतत् शरीरं तु त्वया त्याज्यमेव वर्तते, किन्तु ब्रह्माण्डमपि त्याज्यमस्ति। किमर्थम्?
तर्हि येन केनापि शरीरेण त्वया वारं वारम् एतस्मिन् ब्रह्माण्डे आगन्तव्यं नास्ति। भवतु परमात्मना सुविस्तृतम् इदं ब्रह्माण्डं रचितम् अस्ति, किन्तु अत्र आगन्तव्यं नास्ति। ब्रह्माण्डस्य त्यागः कर्तव्यः अस्ति, अर्थात् कारणशरीरात् अपि मुक्तिः। स्थूलशरीरात्, सूक्ष्मशरीरात्, कारणशरीरात् त्रिभ्यः शरीरेभ्यः मुक्तिः त्यजतु। तथा च अग्रे उक्तं मलभाण्डवत्। त्यागस्तु कर्तव्यः, किन्तु केन प्रकारेण, कया रीत्या, किं विचिन्त्य त्यागः कर्तव्यः। मलभाण्डवत्। यद् इदम् अत्र भाण्ड शब्दस्य अर्थः भवति पात्रं। मलपात्रवत्, यथा किमपि मलपूरितं पात्रं भवति, तस्य पात्रस्य अस्माभिः यथा त्यागः क्रियते, तद्वत् त्वया पिण्डस्यापि ब्रह्माण्डस्यापि त्वया त्यागः कर्तव्यः वर्तते। अर्थात् मलपात्रवत् ब्रह्माण्डं पिण्डाण्डं त्वं त्यज। स्थूल शरीरमपि कार्यं करोति, सूक्ष्म शरीरमपि कार्यं करोति, कारण शरीरमपि कार्यं करोति, किन्तु तत्र कार्यस्य शक्तिः कुतः आगच्छति? तर्हि चैतन्यतत्त्वेन इदं शरीरं कार्यं करोति। चैतन्यतत्त्वेन यावत् कालपर्यन्तं शरीरे चैतन्यतत्त्वम् अस्ति तावत् कालपर्यन्तं। किन्तु यस्मिन् समये, यस्मिन् क्षणे एतस्मिन् शरीरे चैतन्यतत्त्वं कार्यं न करोति, तस्मिन् समये एतस्मिन् शरीरे अस्माभिः प्रकाशः नानुभूयते। अस्माकं सर्वेषाम् अनुभवः वर्तते। यदा शरीरात् जीवः निर्गच्छति, यदा शरीरात् आत्मा निर्गच्छति, पश्चात् एतस्य शरीरस्य प्रकाशः न भवति। शरीरं प्रकाशान्वितं न भवति। शनैः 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 इदं शरीरं स्थूलातिस्थूलं भवति, एवं च तेजोहीनं भवति। मालिन्यम् आगच्छति। बहुकालं यावत् यदि एवमेव स्थाप्यते चेत् पुनः एतस्मिन् शरीरे घृणा भवति, द्रष्टुम् इच्छा न भवति। तर्हि या कापि क्रीडा वर्तते, सा क्रीडा कस्य वर्तते? आत्मनः। तेन कारणेन शरीरं शरीरमस्ति। कारणं शरीरे शरीरी अस्ति इति कृत्वा शरीरं शरीरमस्ति। नान्यथा तु रूपं नास्ति, रङ्गः नास्ति, तादृशं शरीरं भवति। यदा शरीरात् आत्मतत्त्वं निर्गच्छति, पश्चात् शरीरं प्रकाशान्वितं न भवति, प्रकाशितं न भवति। पश्चात् ललाटे शरीरे कुत्रापि तेजः न दृश्यते। तर्हि पश्चात् शरीरं पूर्णरीत्या प्रकाशमयं तेन च अभिव्यक्तं न भवति। या अभिव्यक्तिः वर्तते, शरीरस्य यद् आन्दोलनमस्ति, सञ्चालनमस्ति, तेजः अस्ति, तस्य कारणम् एकमेव वर्तते। एतस्मिन् पिण्डे सूर्यः अस्ति, आत्मा अस्ति इति कृत्वा अस्माभिः एतत् सर्वं चैतन्यपूर्णमस्ति इति अनुभूयते। अतः किन्तु यदा इदं स्थूलशरीरम् एतस्मात् स्थूलशरीरात् आत्मा निर्गच्छति, पश्चात् कः गृहे एतस्य शरीरस्य वार्तां पृच्छति? वार्तां पृच्छति कोऽपि न गेहे। यावद्वित्तोपार्जनसक्तस्तावन् निजपरिवारो रक्तः, पश्चात् धावति जर्जर देहे वा जर्जर गेहे, वार्तां पृच्छति कोऽपि न गेहे।
इदं शरीरं यदा जर्जरितं भवति, शून्यं भवति, चैतन्यरहितं भवति, प्रकाशशून्यं भवति, आत्मतत्त्वविहीनं भवति, पश्चात् वार्तां पृच्छति कोऽपि न गेहे। अस्माकं गृहसदस्याः, गृहसभ्याः अस्मदीयाः, नाम्ना एव ये अस्मदीयाः सन्ति तेव कथयन्ति झटिति निष्कासयन्तु। आरात्रि मृतशरीरं गृहे न भवेत्, इतोपि कालः न व्यतीतः, सायंकालः एव अस्ति, झटिति निष्कासयन्तु, नान्यथा पुनः आरात्रि अत्र इदं शरीरं स्थापनीयं भविष्यति। तर्हि यावत्कालपर्यन्तम् एतस्मिन् शरीरे चैतन्यतत्त्वम् अस्ति तावत्कालपर्यन्तमेव एतस्य पिण्डस्य माहात्म्यं वर्तते। नान्यथा नाम्ना ये अस्मदीयाः सन्ति तेपि अत्र स्पृहां न कुर्वन्ति, झटिति निष्कासयन्तु इति ते एव वदन्ति। अतः यत् तत्त्वं वर्तते, चैतन्यतत्त्वम्, आत्मतत्त्वं, प्रकाशतत्त्वं यदस्ति तस्मिन् शरीरे, तत् चैतन्यप्रकाशतत्त्वं, यस्य प्रकाशतत्त्वस्य इदं शरीरम् एकम् अधिष्ठानं वर्तते, एकं स्थानमस्ति यत्र वसति। एकं नगरम् इति कृत्वा पुरुषशब्दः प्रयुक्तः वर्तते। पुरीषु शेते इति पुरुषः अस्माकं शरीरे आत्मा शेते विराजते इति कृत्वा पुरुषः। तर्हि अत्र अधिष्ठानमस्ति। एतस्मिन् शरीरे आत्मतत्त्वं वर्तते तावत्कालपर्यन्तं सर्वैः सह अस्माकं सम्पर्कः सम्बन्धः भवति। वस्तुतः सांसारिकाः सम्पर्के भवन्ति शरीरस्य, न तु आत्मना सह तेषां सम्पर्कः सम्बन्धः शरीरेण। किन्तु तेन शरीरेण सम्पर्कः तावत्कालपर्यन्तं वर्तते यावत्कालपर्यन्तम् एतस्मिन् शरीरे आत्मा अस्ति। नान्यथा शरीरेण सह कस्यापि सम्पर्कः सम्बन्धः नास्ति। तर्हि एकम् आत्मतत्त्वम् अस्ति इति कृत्वा सूत्रे मणिगणा इव, सूत्रे मणिगणा इव श्रीमद्भगवद्गीतायाः 7th-अध्यायस्य 7मः श्लोकः स्यात्। अत्रापि उक्तम् आत्मतत्त्वमस्ति इति कृत्वा सर्वैः सह अस्माकं सम्बन्धः भवति। पश्चात् शरीरविषये कोऽपि किमपि न पृच्छति। तर्हि यावत्कालपर्यन्तम् एतस्मिन् शरीरे चैतन्यतत्त्वमस्ति तावत्कालपर्यन्तं तस्मिन्नेव समये त्वया तेन चैतन्यतत्त्वेन सह तस्य परब्रह्मणः सम्पर्कः त्वया साधनीयः वर्तते। तत्तव लक्ष्यमस्ति। तमसो मा ज्योतिर्गमय इत्यस्य त्वया केवलम् उच्चारणं कर्तव्यमस्ति इति न अनुभवः कर्तव्यः वर्तते। किन्तु अत्र भगवत्पादैः महत्वपूर्णं तु तत् कथितं यत् पिण्डं त्यज्यतां ब्रह्माण्डम् अपि त्यज्यताम् इति कृत्वा क्रियापदं दत्तं त्यज्यताम्, त्यज्यताम्, आत्मना त्यज्यताम्। त्यागः कर्तव्यः अस्ति। त्यागः शरीरेण न भवति, त्यागः आत्मना भवति। कर्णः कवचकुण्डलं दत्तवान् किन्तु न केवलं शरीरेण अपि तु आत्मना। त्यागः कृतः चेत् दधीचि मुनिः अस्थिदानं करोति न केवलं शरीरेण, शरीरस्य भवतु शरीरस्य एकम् अङ्गमस्ति, भागः वर्तते शरीरस्य, किन्तु यदि देयमस्ति चेत् आत्मना देयम्। तर्हि अत्रापि उक्तं पिण्डाण्डम् अपि त्यज्यतां ब्रह्माण्डम् अपि त्यज्यताम्। यदि सत्यस्य त्वया पूर्णरीत्या अनुभवः कर्तव्यः वर्तते
यदि तव अस्तित्वं परमात्मनि विलीनं भवेत् तादृशं यदि त्वम् इच्छसि चेत् मलभाण्डवत् पिण्डाण्डं त्यज्यतां मलभाण्डवत् ब्रह्माण्डम् अपि त्यज्यताम्। एवं च प्रकाशेन प्रकाशं प्रति गच्छ, प्रकाशात् प्रकाशं प्रति गच्छ। त्वयि अपि प्रकाशः, त्वं बिन्दुः सः सिन्धुः, तै बिन्दोः यात्रा भवति सिन्धुं प्रति चेत् तवापि यात्रा भवतु। अत्र एकः विशिष्टः अर्थः तादृशः भवति यत् तमसो मा ज्योतिर्गमय इति। वास्तविकरूपेण तत् सत्यं नास्ति। भवतु तत्र अज्ञानात् ज्ञानं प्रति गन्तव्यमस्ति इति कथनस्य तात्पर्यं वर्तते। अज्ञानस्य अन्धकारात् ज्ञानस्य ज्योतिं प्रकाशं प्रति त्वया यातव्यमस्ति, गन्तव्यमस्ति इति भावः वर्तते। किन्तु अत्र भगवत्पादेन यदुक्तं तेनाधारेण यदि वक्तव्यमस्ति चेत् कीदृशं वाक्यं भवितुमर्हति? स्वल्पप्रकाशात् अधिकप्रकाशं प्रति गच्छ। त्वयि अपि आत्मतत्त्वं तु विराजते। आत्मतत्त्वस्य एकं चैतन्यं भवति, चैतन्यस्य एकः प्रकाशः भवति। सः प्रकाशः न्यूनः अस्ति, लघु अस्ति, किन्तु त्वया अधिकः प्रकाशः यत्र वर्तते, यस्मिन् वर्तते, तत्र त्वया यात्रा पूर्णा कर्तव्या अस्ति। तदर्थं बाधकद्वयम्। एका बाधा वर्तते पिण्ड, द्वितीया बाधा अस्ति ब्रह्माण्डं। तर्हि द्वयमपि त्यज्यताम्। अत्र दामोदरलीला भवति। दामोदरलीलायां किं भवति? अङ्गुलद्वयं रज्जुः न्यूनतां गच्छति। तर्हि अत्रापि पिण्डम् अपि मध्ये आगच्छति, ब्रह्माण्डमपि मध्ये आगच्छति। एतद्वयं यदि त्वया त्यज्यते, त्यागं करोषि, त्वया एतयोः द्वयोः त्यागः क्रियते चेत्, किन्तु उपमा बहु विचित्रा प्रदत्ता वर्तते, मलभाण्डवत्। तर्हि बिभत्सरसस्य यथा स्थायी भावः अस्ति जुगुप्सा, जुगुप्सा एकवारं भवति, तद्दृष्ट्वा पश्चात् तत्र प्रीतिः न भवति। अतः भगवत्पादे तथा उक्तं वर्तते, पिण्डस्य मलभाण्डवत् त्वया कदाचित् कल्पना कृता स्यात्, तादृशं दृश्यं तो कदाचित् त्वया दृष्टं स्यात्, किन्तु ब्रह्माण्ड विषये अपि परमात्मना भगवत्पादेन तथा उक्तं यद् मलभाण्डवत् ब्रह्माण्डमपि त्यज्यताम्। इदम् उक्तं। यथा सुवर्णे अस्माकं कदाचित् स्पृहा वर्तते, विचारयन्तु। सुवर्णे कदाचित् इदानीं धातुषु सुवर्णस्य सर्वाधिकः महिमा वर्तते, किन्तु शास्त्रेषु किम् उक्तं? शास्त्रेषु उक्तं सुवर्णम् अर्थात् अग्नेः मलं। तथापि अस्माभिः ध्रियते, कदाचित् धारयामः, किन्तु वस्तुतः अग्नेः मलम् अस्ति। तद्वत् पिण्डस्य मलतत्त्वं कदाचित् अनुभूतं स्यात्, किन्तु ब्रह्माण्ड विषये अपि तथैव उक्तं, तदपि तथैव अस्ति। तर्हि एतस्य एकः अर्थः भवति, त्वदीयं शरीरं यत् पिण्डमस्ति तद् व्यष्टिः अस्ति। एवं च ततः त्वया यात्रा कर्तव्या अस्ति समष्टिं प्रति, किन्तु तत्रापि स्थेयं नास्ति। यदा त्वं गर्भे भवसि, अस्माकं स्थितिः गर्भे भवति। श्री सुखदेव मुनिः अपि बहिः नागच्छति, गर्भे भवति। कारणं सः जानाति, बहिरागमिष्यामि चेत् मायया अहं ग्रस्तः भविष्यामि। अष्टावक्र मुनिः अपि मातुः गर्भे एव स्थित्वा स्वपितरम् उद्दिश्य कथयति यदत्र स्वरसञ्चालने भवतां दोषः वर्तते, सम्यक् प्रकारेण शुद्धम् उच्चारणं कुर्वन्तु,
शुकदेवमुनिः तथा न कथयति व्यासाय, किन्तु कीदृशी भारतीया संस्कृतिः तत्र पुनः उक्तं यदत्र अष्टावक्रमुनिः किन्तु पिता अपि ज्ञानं तु तस्मिन् आसीत्, किन्तु ज्ञानस्य गर्वः अधिकः आसीत् इति कृत्वा तेन यदा यदा गर्भे यः पुत्रः स्थितः तेन क्षतिः निष्कासिता तदा तदा तस्मै शापः प्रदत्तः वा कठोरवचनानि उक्तानि, येन कारणेन तस्य विविधानि अंगानि वक्राणि जातानि। तर्हि अत्र पिण्डमस्ति, शरीरमस्ति, गर्भे अस्माकं कदाचित् स्थितिः वर्तते, माता एव तत्रापि अस्माकं पोषणं करोति। वस्तुतः माता अस्माकं पोषणं करोति इति तु स्थूलरूपेण वक्तुं शक्यते, नान्यथा गर्भेपि परमात्मा एव जीवात्मनः रक्षां करोति। तस्य उदाहरणं राजा परीक्षित् अस्ति। उत्तरायाः गर्भे स्वयं परमात्मा एव रक्षति। श्रीमद्भागवत महापुराणे तृतीय स्कंधे जीवस्तुतिः आगच्छति। यदि अनुकूलता अस्ति चेत् अद्य भवद्भिः सा जीवस्तुतिः अद्य पठनीया। यत्र गर्भे स्थितः जीवः कीदृशः ज्ञानी अस्ति, एवं च केन प्रकारेण सः जीवः भगवन्तं प्रार्थयति, तस्मिन् समयेपि वयं ज्ञानिनः। मातुः गर्भात् अस्माकं जन्म न जातं, तथापि जीवः परमात्मानं स्तौति। तर्हि स्तुतिः पुनश्च ज्ञानपूर्णा सा स्तुतिः, न केवलं भक्तिपूर्णा, तत्र ज्ञानमप्यस्ति। अर्थात् मातुः गर्भे यदा अस्माकं स्थितिः भवति तदानीं वयं पूर्णरीत्या ज्ञानिनः भवामः। बालकस्य शिशोः यदा जन्म भवति, मातुः गर्भात् अवतरणं भवति, आगमनं भवति, नालच्छेदः भवति, सपदि सत्वरम् अनुक्षणं तस्मिन्नेव काले किमर्थं सः शिशुः रुदति? शास्त्रेषु कारणं प्रदत्तं वर्तते। मातुः गर्भे यद् पूर्णं ज्ञानमासीत् तेन ज्ञानेन सह विच्छेदः सञ्जातः, तस्मात् ज्ञानात् सः विच्छिन्नः जातः इति कृत्वा सः रुदति बाल्यावस्थायाम्। एवं च कदाचित् कश्चित् बालकः, कश्चित् शिशुः जन्मानन्तरमपि न रुदति चेत् जनाः मिलित्वा रोदयन्ति। किमर्थं न रुदेत्? रोदयन्ति, पश्चात् सः रुदति। विस्मरतु, त्वया रोदनं न कृतम् इति कृत्वा जन्मानन्तरमपि सर्वं ज्ञानं तव स्मरणे वर्तते। विस्मर विस्मर, तत् सर्वं ज्ञानं विस्मर, इदानीं संसारं प्रविष्टः, त्यजतु। तर्हि परमात्मना यद् ज्ञानं गर्भे प्रदत्तमासीत् तदेव ज्ञानं पुनः अत्र भूतले ब्रह्मांडे स्थित्वा पूर्णरीत्या प्राप्तव्यमस्ति। पश्चात् एतस्य ब्रह्मांडस्यापि मलभाण्डवत् त्यागः कर्तव्यः वर्तते। लक्ष्यमस्ति ज्ञानप्राप्तिः, ऋते ज्ञानान्न मुक्तिः। ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति। श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः। तर्हि एवं प्रकारेण यदि मनुष्यः ज्ञानेन पूर्णः भवति, परमात्मना बहु महिमा गीतः वर्तते ज्ञानस्य। तर्हि त्वं पिण्डे भव वा ब्रह्माण्डे भव, किन्तु ज्ञानेन पूर्णो भव, येन अन्ततो गत्वा एतद् ज्ञानमपि आवश्यकं। यद् इदं पिण्डम् इदं शरीरम् अपि मलभाण्डं वर्तते, मलपात्रमस्ति, इदं ब्रह्माण्डमपि मलपात्रमस्ति। मया द्वयोः अपि त्यागः सुखपूर्वकं कर्तव्यः वर्तते। मनुष्यः स्वविशालभवनमपि प्रीत्या प्रेम्णा त्यक्तुं न शक्नोति। सः विचारयति एतस्मिन् जन्मनि तु मया एतादृशं गृहं भवनं प्राप्तं, कदाचित् न वदति, सः तथैव वदति। इदानीं पुनः यदि मम आगमनं भवति चेत् एतस्मादपि सुन्दरं भवनम् अहम् अभिलषामि, कृपया तादृशं गृहं देयम् इति सम्प्रार्थ्य सः गच्छति।
अर्थात पुनः आगमनस्य चीटिका सज्जा एव वर्तते, रिटर्न टिकेट कन्फर्म इति धिया सह सर्वं विचिन्तयति करोति। अत्र भगवत्पादाः कथयन्ति यदा त्वया ज्ञानं प्राप्यते तेन ज्ञानेन यदा त्वं परिपूर्णः भवसि पश्चात् त्वया इदं शरीरं सुखपूर्वकं तु कोऽपि किमपि त्यक्तुं न शक्नोति। यावत् कालपर्यन्तम् इदं शरीरं सुखं ददाति तावत् कालपर्यन्तं विचारः नागच्छति यद् मया शरीरं त्याज्यं वर्तते एवं च इदं शरीरं मलभाण्डवद् अस्ति। किन्तु यदा शरीरे पीडा भवति, रोगाः समायान्ति, पुनश्च सः पर्यङ्के एव स्थित्वा कालयापनं करोति, शरीरे बहवः रोगाः सन्ति, शरीरम् अशक्तं वर्तते, पराधीनता आगच्छति, तस्मिन् समये सः प्रार्थयति, हे भगवन् मां गृहाण, अहमत्र स्थातुं नेच्छामि। किन्तु तस्मिन् समयेपि सः पिण्डाण्डं त्यक्तुं विचारयति, ब्रह्माण्डं त्यक्तुं तथापि न विचारयति। अत्र भगवत्पादे उक्तं यदा पिण्डे स्थित्वा त्वया वृद्धावस्थायां पीडा अनुभूयते चेद् विचारयतु 84,00,000 योनिषु तव यात्रा भविष्यति, तया यात्रया एतस्मिन् ब्रह्माण्डे कियती पीडा भविष्यति, तस्याः पीडायाः तु अस्माभिः विचारः एव न क्रियते। अतः भगवत्पादैः उक्तं यत् पिण्डाण्डं त्यज्यतां ब्रह्माण्डम् अपि त्यज्यतां मलभाण्डवत् त्यज्यताम्। प्रकाशात् प्रकाशं प्रति गच्छ, किन्तु स्वल्प प्रकाशात् पूर्णं प्रकाशं प्रति गत्वा अनासक्त भावेन पिण्डं त्यज ब्रह्माण्डं त्यज। एवं प्रकारेण यदि द्वयोः अपि त्वया त्यागः क्रियते, सुखपूर्वकं त्यागः क्रियते, तद्वत् यथा एकस्मिन् पात्रे मलम् अस्ति तर्हि मलत्यागविषये अस्माभिः विचारः न क्रियते, अनासक्त भावेन तद् मलपात्रं मलं च अस्माभिः त्यज्यते, तद्वत् एतत् शरीरम् अस्माभिः त्याज्यमस्ति, तद्वत् ब्रह्माण्डात् अस्माभिः निर्गन्तव्यमस्ति इति अत्र भगवत्पादानां कथनं स्यादिति अहम् आकलयामि। अस्तु, कालः सञ्जातः इति कृत्वा अयं जनः अत्रैव विरमति, किन्तु त्यज्यतां तेन त्यक्तेन भुञ्जीथा। अत्र तु भुञ्जीथा इत्यस्य विषयस्य चर्चा एव नास्ति, त्यागः नाम त्यागः, त्यक्त्वा गन्तव्यमस्ति चेत् गन्तव्यमस्ति। द्वाभ्यां श्लोकाभ्यां सत्रमिदं भगवच्चरणयोः समर्प्य अस्माभिः पूर्णं क्रियते। धर्मस्य विजयो भूयात् अधर्मस्य पराभवः, प्राणिनां चैव सद्भावः भूयाद् विश्वस्य मङ्गलम्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। ॐ